भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्। भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्।
भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्
भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्
भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्
भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्
भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम् भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणम्
भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं भस्मलेपं त्रिपुण्डं च रुद्राक्षं कण्ठे भूषणं नागयज्ञोपवीतं च वन्दे महाकालरूपिणं